मुक्तबंधः स्वतंत्रता दिवस इदानीं अमृतरूपेण अतिरूपेण वैशिखा अतिगर्भेण रावणः अति दानादवरितभो अति सर्वतमते जदा अवस्थि अमृतरूपेण भवति तदा एव कल्याणं पूर्वम् अवस्थि आसीत् इदानीं स्वतंत्रता पञ्च सप्ततिः अभवत् इदानीं अमृतरूपेण अधिकं न स्वीकरोमि अनेन मार्गेण गच्छामि तदा एव अमृतं रूपम् अमृतरूपेण कार्यं तस्य पथस्य बहिर्न भवा इति विषये अवलम्ब्य आचार्यमहोदयः उक्तवन्तः इदानीं अस्याः सभायाः उपाध्यक्षरूपेण विराजमानः राजनी स्वामी गोविंदादि महाभागा एतान् निवेदयामि स्वस्य विचारा अस्मान् आदाय इष्यन्ति।